श्रीमन्नारायणीयं दशकं 22 अजामिळो नाम महीसुरः पुरा चरन् विभो धर्मपतान् गृहाश्रमी गुरोर्गिरा काननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलां स्वतः प्रशान्तोऽपि तथा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः तथौ भवन्नाम युते सुते रतिम् समृत्युकाले यमराजकिङ्करान् भयङ्करां स्त्रीन् अभिलक्षयन् भिया पुरामणाक्त्वद् स्मृतिवासनाबलाज् जुहावनारायणनामकं सुतं दुराशयस्यापि तदा त्वनिर्गत त्वदीयनामाक्षरमात्रवैभवात् पुरोऽभिपेदुर्भवदीयपार्षदाश्च चतुर्भुजापीतपटा मनोहरा अमुञ्च सम्पाश्य विकर्षतो भटान् विमुञ्चते त्यारुरुदुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथं तु निष्कृते कृतेऽपि बोधण्डनमस्ति पण्डिता न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बबाशिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा बबाशिरे अनेन भो जन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदगृहीन्नाम भयाकुलो हरे इति प्रभो त्वत्पुरुषा बबाशिरे नृणाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्य गौघान् महिमास्य तादृशः यदाग्निरेधांसि यतौषधं गदान् इति प्रभो त्वत्पुरुषा बबाशिरे इति ऋतैर्याम्य भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करा वेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्ष दुच्छकै सदेव वातालयनाथ पाहि मां श्रीहरये नमः श्री पोन्नु गुरुवायूरप्पने शरणं श्री चोटानिक्करे भगवति अम्मये शरणं आनंद चिन्मयने शरणं नारायण अखिल गुरो भगवन्नमस्ते सर्वत्र गोविंद नाम संकीर्तनं गोविंद गोविंद।